नमः सर्वेभ्यः। नमो गुरुभ्यः। इदानीं तु जीवस्य लक्ष्यं तस्मिन् विषये किञ्चित् चर्चा कर्तुमिच्छामि। जीवः प्रतिशरीरं भिन्नः इति तर्कसङ्ग्रहे उक्तमेव अस्ति। अर्थात् जन्यसुखादीनाम् अधिकरणत्वं जीवस्य लक्षणं। सुखादि इत्युक्ते सुखदुःखादिकं सुखदुःखादि अधिकरणत्वं जीवे। यदि वयं वदामः खलु ब्राह्मणोऽहं, श्यामोऽहं, पाचकोऽहं, किञ्चिदपि एव वदामः, अहं पदेन किं विवक्षितम् अत्र अस्ति? आत्मा विवक्षितं वा, जीवः विवक्षितः वा इत्युक्ते तत्र समाधानम् एवं लभ्यते, शरीरमेव विवक्षितः भवति। तत्र अहं पदेन शरीरत्वमेव विवक्षितं, शरीरमेव विवक्षितं भवति। शरीरमेव आत्मा वा इति चिन्तायां चर्चा चार्वाकाणां मतं तु शरीरमेव आत्मा। अहं प्रत्ययवेद्यः आत्मा शरीरम् इति चार्वाकाणां। यदि शरीरमेव आत्मा स्यात्, करपादीन यदि कर्तनं भवति किञ्चित् भवति। यदि करः नास्ति चेत्, करः गच्छति चेत्, पादः नास्ति चेत् शरीरनाशः किञ्चित् भवति। आत्मनः नाशः भवति वा इत्युक्ते न भवति। अतः शरीरम् आत्मा तु भवितुं न शक्यते। प्रत्ययं किं कश्चित् अवयवः नूतनः उद्भवति, कश्चित् पुरातन अवयवः नश्यति, एवमेव तदापि आत्मा न नश्यति। अस्माकं जन्म तु शरीरं तु यदा नूतनानि वस्त्राणि वयं गृहीत्वा जीर्णानि वस्त्राणि इति भगवद्गीतायाम् उक्तमेव अस्ति। तदेव अस्माकं शरीरमपि न आत्मा। यदि शरीरम् एव आत्मा स्यात्, शरीरस्य अपचये वा या उपचये वा अवयवे नूतनः स्यात् खलु, तदा अपचये आत्मनाशः, उपचये नूतन आत्मा इति भवति। किन्तु तदा वर्तते वा इत्युक्ते न। शरीरं तु अनुगतः, अन्यथा कृतः न कृताभ्याजं प्रसन्तदोषः भवति। अतः शरीरम् आत्मा न भवति। केचित् वदन्ति इन्द्रियाणि न। यदि इन्द्रियाणाम् आत्मत्वम् अस्ति, इन्द्रियम् आत्मा इत्यस्ति चेत्, यदि शरीरम् आत्मा न चेत् इन्द्रियाणाम् आत्मत्वमेव अङ्गीकुर्मः इत्यपि चिन्तितं भवति। इति चेत् न। योऽहम् अद्राक्षं घटं, सोऽहम् इदानीं स्पृशामि इति अनुसन्धान अभावात् एवम् अहं प्रत्ययस्तु अत्र एकः एव। यदि इन्द्रियमेव आत्मा चेत् येन चक्षुरेन्द्रियेण घटं दृष्टं कारणवशात्, यदि तस्य चक्षुरेन्द्रियस्य नाशः भवति, तदा आत्मनः अपि नाशः भवति। यदि इन्द्रियमेव आत्मा स्यात्, तदा आत्मनः नाशः भवति चेत् घटादि स्मरणमपि न भवेत्। तदा भवति वा इत्युक्ते तदा तु न भवति। तदेव अन्य अनुभूतस्य अन्यस्य अनुसन्धानयोगात् ये यदा भवति, यदि चैत्रेण दृष्टं विषयं मैत्रेण स्मरितुं शक्यते वा? मैत्रेण श्रुतं वाक्यं देवदत्तेन श्रोतुं शक्यते वा? एवं न खलु। चक्षुरेन्द्रियेण दृष्टस्य त्वगिन्द्रियेण स्मरणम् इत्यपि न भवति। इन्द्रियम् आत्मा अस्ति चेत् सर्वत्र तत्र व्यापकत्वं वर्तते खलु, तथा न भवति। इन्द्रियमपि आत्मा न स्यात्, अन्यदा इन्द्रियनाशे आत्मनः नाशः भवति, तथा कदापि न भवति। तस्मात् देहेन्द्रियात् अतिरिक्तः एव आत्मा भवति। सुखदुःखादिवैचित्र्यं प्रतिशरीरं भिन्नः भवति। यदा अन्यदा आत्मनः एवम् अन्यथा नास्ति चेत् सर्वस्यापि एकमेव सुखं स्यात्। यदि आत्मा एक एव इति वदामः, सर्वस्य एकविधेन सुखः स्यात्, सर्वस्य एकविधेन दुःखमपि अनुभूयते, तदा तु न भवेत्। अतः कर्मणः अनुसारेण जन्म कृत पुण्यपापानाम् अनुसारेण प्रकारेण सुखं वा दुःखं वा अस्माकं भवति। जीवेषु भिन्नः अनुभवः स्वकृतपापपुण्येभ्यः एव वर्तते। एकः सुखम् अनुभूयते, तथैव समये अन्यः दुःखम् अनुभूयते तस्मिन्नेव समये। अतः
यद्वस्तु एकस्य सुखदायकं मम यत् प्रीतिकरम् अन्यस्य सः दुःखकरमपि भवितुम् अर्हति। अतः सर्वस्य समानं न भवति सुखदुःखस्य अनुभवः। सुखदुःखस्य अनुभवः वैचित्र्यम् अस्ति। यतः प्रतिशरीरं जीवः भिन्नः इति उच्यते। एकः जीवः सर्वशरीरेषु वर्तते चेत् एक एव सुखम् अनुभूयते, एकमेव सुखम् अनुभूयते, एकमेव दुःखम् अनुभूयते, तथा तु न भवति। यदि एकस्मिन्नेव समये अहं सुखम् अनुभवामि तदा तस्मिन् मम सुखमेव तस्य दुःखकरः अपि भवति, कदाचित् तदापि भवितुमर्हति खलु। अतः एक स्वार्थात् जीवः अतिरिक्तः प्रतिशरीरं जीवं भिन्नः अस्ति, अतिरिक्तः एव शरीरात् अतिरिक्तः इन्द्रियाणाम् अपि अतिरिक्तः एव जीवः भवति। स च इत्युक्ते जीवः एकः विभुः नित्यः च। विभुः नाम सर्वमूर्तद्रव्यसंयोगित्वं, तस्य परिमाणं निश्चीयते, स च न अणुपरिमाणः भवति। सर्वशरीरव्यापी सुखादि सुखादि अनुपलभ्य प्रसंगात् इति ग्रन्थे उक्तम्। यदा नद्याम् अस्माभिः स्नानं क्रियते चेत् सर्वं शरीरं सुखम् अनुभूयते। अतः अणुपरिमाणं तु न भवति। मध्यमपरिमाणं वा इत्युक्ते यदि मध्यमपरिमाणं सर्वं तद् अनित्यम् इति व्याप्तिनियमः मध्यमपरिमाणं। मध्यमपरिमाणं परमाणुपरिमाणं परममहत्परिमाणम् इति तत् परित्यज्य यत् परिमाणं तत्सर्वं मध्यमपरिमाणम्। अणुपरिमाणं महत्परिमाणं तत् परित्यज्य सर्वमपि मध्यमपरिमाणमेव वर्तते। परमाणुः आकाशादिकं परित्यज्य सर्वमपि मध्यमपरिमाणान्तर्गतमेव वर्तते। परमाणु आकाशादिके वर्तते, अस्माभिः पठितम् अस्ति। यदि अनित्यं स्यात् कृतहान अकृताभ्यागमप्रसङ्गात्, कृतहानम् इत्युक्ते यत् कृतं तस्य नाशः कृतहानम्, अकृताभ्यागमः अकृतस्य प्राप्तिः, धर्माधर्मौ पापपुण्यं। ये प्रारब्धकर्मणा अस्माकं जन्म सुखदुःखादिकम् इति विषयस्य भङ्गः स्यात्। सञ्चितकर्माणां फलदायकत्वमपि न भवति तथा। यदि आत्मा मध्यमपरिमाणः चेत् अनित्यः भवति खलु। मध्यमपरिमाणः अस्मिन् जन्मनि शरीरराशि आत्मा नश्यति, तदा कृतपापपुण्यानां नाशः आधाराभावात् अन्यजन्म अकस्मात् भवति चेत् वैचित्र्यम् इति कथं भवति? तत्र वैचित्र्यं किमस्ति? किञ्चिदपि नास्ति। अकृतस्य पुण्यपापस्यैव फलम् अनुभूयते इति भवति। अतः आत्मनः नित्यत्वमेव अङ्गीकर्तव्यम् अस्ति। मध्यमपरिमाणः नित्यत्वं नास्ति आत्मनः इति वक्तुं न शक्यते। अन्यथा सुखदुःख कृत पापपुण्येभ्यः फलितरूपेण सुखदुःखम् कथं सुखदुःख अनुभवे वैचित्र्यं कथम् अङ्गीक्रियते, कथं वक्तुं शक्नुमः? अतः आत्मनः नित्यत्वं तु अङ्गीकर्तुं भवति। अतः यदि आत्मा परमाणुः न मध्यमपरिमाणमपि न चेत् शिष्टः परममहत्परिमाणमेव भवति। परमाणुः न इत्युक्तमर्थः। यदि मध्यमपरिमाणः अपि नास्ति चेत् वर्तते शिष्टः कः? परममहत्परिमाणः। परममहत्परिमाणं यस्य तस्य विभुत्वमपि वर्तते, अतः आत्मनः विभुत्वमपि अस्ति। अतः आत्मा विभुः। विभुत्वम् इत्युक्ते सर्वमूर्तद्रव्यसंयोगित्वं भवति। इदं परममहत्परिमाणे एव सम्भवति। अतः आत्मा नित्यः विभुः अपि स्वीकर्तुं शक्यते। धन्यवादाः। नमो नमः।